ओम श्री गुरुभ्यो नमः। हरिः ओम। रामो राजमणिः सदा विजयते, रामं रमेशं भजे। रामेणाभिहता निशाचरचमूः, रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहं। रामे चित्तलयः सदा भवतु मे, भो राम मामुद्गर। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये, ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं, देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। नमः सर्वेभ्यः। Welcome to you all for today's Gita chanting session. Hello? 1 minute. Shiva Muthuswami Mahodaya. Namaste, Magodaya. Namaste. Are you ready, sir? Yes, sir. Gita Shlok Dashakam. गीताया श्लोकदशकम् गीताया श्लोकदशकम् Dashakam Mahodaya. Dashakam. Dasha. 10 shlokas. Shloka Dashakam. दशकम् Dasha. Sha. श्लोक Shankara Sha. दशकम् Correct. सप्तपञ्चचतुष्टयम् चतुष्टयम् द्वौ त्रीनेकं तदर्धं वा, द्वौ त्रीनेकं तदर्धं वा, द्वौ त्रीनेकं तदर्थं वा, द्वौ त्रीनेकं because tata dada na ta is there. द्वौ त्रीनेकं तदर्धं वा, द्वौ त्रीनेकं तदर्थं वा, तदर्धं वा. Oh, तदर्थौ वा. Okay. द्वौ त्रीनेकं तदर्थौ वा. श्लोकानाय पठेन्नरः, श्लोकानाय पठेन्नरः, श्लोकानाय पठेन्नरः, श्लोकानाय पठेन्नरः। उत्तमं महोदय। गीताया श्लोकदशकं सप्तपञ्चचतुष्टयम्। Will join. गीताया श्लोकदशकं सप्तपञ्चचतुष्टयम्। Very good. गीताया श्लोकदशकं सप्तपञ्चचतुष्टयम्। द्वौ त्रीनेकं तदर्धं वा, श्लोकानाय पठेन्नरः, द्वौ त्रीनेकं तदर्थं वा, श्लोकानाय पठेन्नरः। द्वौ त्रीनेकं तदर्थौ वा, श्लोकानां नाय पठेन्नरः। बहुत उत्तमं महोदय, बहुत उत्तमं। शुभा नारायण भगिनी. Yes, Prabhu. Welcome. गीताया श्लोकदशकं सप्तपञ्चचतुष्टयम्। गीताया श्लोकदशकं सप्तपञ्चचतुष्टयम्। गीताया श्लोकदशकं सप्तपञ्चचतुष्टयम्। द्वौ त्रीनेकं तदर्धं वा, श्लोकानाय पठेन्नरः, द्वौ त्रीनेकं तदर्धं वा, श्लोकानां यः पठेन्नरः। द्वौ त्रीनेकं तदर्धौ वा,
श्लोकानां यः पठेन्नरः। उत्तमं भगिनि। गीताया श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौ त्रीनेकं तदर्थं वा श्लोकानां यः पठेन्नरः। गीताया श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौ त्रीनेकं तदर्थौ वा श्लोकानां यः पठेन्नरः। गीताया श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौ त्रीनेकं तदर्थौ वा श्लोकानां यः पठेन्नरः। बहु उत्तमं भगिनि, बहु उत्तमं। विल गो टू दी श्लोका नंबर 16. शंकर राव महोदय, are you ready? Yes. Okay. चंद्रलोकमवाप्नोति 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 वर्षाणामयुतं ध्रुवम् वर्षाणामयुतं ध्रुवं वर्षाणामयुतं ध्रुवं गीता पाठ समायुक्तः गीता पाठ समायुक्तः गीता पाठ समायुक्तः मृतो मानुषतां व्रजेत् मृतो मानुषतां व्रजेत् मृतो मानुषतां व्रजेत् चंद्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवम् चंद्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवं चंद्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवम् गीता पाठ समायुक्तः मृतो मानुषतां व्रजेत् गीता पाठ समायुक्तः मृतो मानुषतां व्रजेत् गीता पाठ समायुक्तः मृतो मानुषतां व्रजेत्। बहुत उत्तमं महोदय, बहुत उत्तमं। श्रीधर महोदय। हाँ महोदय। चंद्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवम् चंद्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवम् चंद्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवम् गीता पाठ समायुक्तः मृतो मानुषतां व्रजेत् गीता पाठ समायुक्तः मृतो मानुषतां व्रजेत् गीता पाठ समायुक्तः मृतो मानुषतां व्रजेत् चंद्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवम् गीता पाठ समायुक्तः मृतो मानुषतां व्रजेत् चंद्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवम् गीता पाठ समायुक्तः मृतो मानुषतां व्रजेत् चंद्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवम् गीता पाठ समायुक्तः मृतो मानुषतां व्रजेत्। बहुत उत्तमं महोदय, बहुत। वैद्यनाथन महोदय। नमस्ते महोदय। गीताभ्यासं पुनः कृत्वा गीताभ्यासं पुनः कृत्वा गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम्
लभते मुक्तिमुत्तमाम् लभते मुक्तिमुत्तमाम् गीतेत्युच्चार संयुक्तः गीतेत्युच्चार संयुक्तः गीतेत्युच्चार संयुक्तः म्रियमाणो गतिर्लभेत् म्रियमाणो गतिं लभेत् म्रियमाणो गतिं लभेत् उत्तमं महोदय। गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् गीतेत्युच्चार संयुक्तः म्रियमाणो गतिर्लभेत् गीतेत्युच्चार संयुक्तः म्रियमाणो गतिं लभेत् गीतेत्युच्चार संयुक्तः म्रियमाणो गतिं लभेत्। उत्तमं महोदय। Thanks, sir. दुर्गाराव भगिनी। यस महोदय। गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् गीतेत्युच्चार संयुक्तः म्रियमाणो गतिर्लभेत् गीतेत्युच्चार संयुक्तः गीतेत्युच्चार संयुक्तः म्रियमाणो गतिं लभेत् गीतेत्युच्चार संयुक्तः म्रियमाणो गतिं लभेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् गीतेत्युच्चार संयुक्तः म्रियमाणो गतिर्लभेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् गीतेत्युच्चार संयुक्तः म्रियमाणो गतिं लभेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् गीतेत्युच्चार संयुक्तः म्रियमाणो गतिं लभेत्। बहु उत्तमं भगिनी। श्वेता भगिनी। नमस्ते महोदय। गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् गीतेत्युच्चार संयुक्तः म्रियमाणो गतिर्लभेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् गीतेयुच्चार संयुक्तः म्रियमाणो गतिर्लभेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् गीतेयुच्चार संयुक्तः गीतेत्युच्चार संयुक्तः म्रियमाणो गतिर्लभेत्। उत्तमं भगिनी। You missed 15-16. We will do it later. Okay. Okay. गायत्री भगिनी। नमस्ते महोदय। नमस्ते भगिनी। गीतार्थश्रवणासक्तः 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 महापापयुतोऽपि वा महापापयुतोऽपि वा महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति वैकुण्ठं समवाप्नोति वैकुण्ठं समवाप्नोति
विष्णुना सह मोदते विष्णुना सह मोदते विष्णुना सह मोदते गीतार्थश्रवणासक्तः महापापयुतोऽपि वा गीतार्थश्रवणासक्तः महापापयोति तोऽपि वा योति वा गीतार्थश्रवणासक्तः महापापयुतोऽपि वा गीतार्थश्रवणासक्तः महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते वैकुण्ठं समवाप्नोति विष्णुना सह मोदते वैकुण्ठं समवाप्नोति विष्णुना सह मोदते। उत्तमं भगिनी। प्रणव महोदय। यस महोदय। गीतार्थश्रवणासक्तः महापापयुतोऽपि वा गीतार्थश्रवणासक्तः महापापयुतोऽपि वा गीतार्थश्रवणासक्तः महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते वैकुण्ठं समवाप्नोति विष्णुना सह मोदते वैकुण्ठं समवाप्नोति विष्णुना सह मोदते गीतार्थश्रवणासक्तः महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते गीतार्थश्रवणासक्तः महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते गीतार्थश्रवणासक्तः महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते। बहु उत्तमं महोदय। श्वेता भगिनी। यस महोदय। गीतार्थश्रवणासक्तः महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते गीतार्थश्रवणासक्तः महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते। बहु उत्तमं भगिनी। We'll go to the next one. शिवामुत्तुस्वामी महोदय। महोदय। गीतार्थं ध्यायते नित्यं गीतार्थं ध्यायते नित्यं गीतार्थं ध्यायते नित्यं गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः कृत्वा कर्माणि भूरिशः कृत्वा कर्माणि भूरिशः कृत्वा कर्माणि भूरिशः। Here जीवन्मुक्तः स विज्ञेयः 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 देहान्ते परमं पदम् देहान्ते परमं पदं देहान्ते परमं पदम् गीतार्थं ध्यायते नित्यम्
नित्यं कृत्वा कर्माणि भूरिशः गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम् जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम् जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम् बहुत्तमं महोदय शुभा नारायण भगिनी यस प्रभु गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम् जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम् जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम् उत्तमं भगिनी गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम् गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम् गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम् बहुत्तमं भगिनी श्वेता भगिनी Yes, ma'am. गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम् गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम् बहुत्तमं भगिनी बहुत शंकरराव महोदय यस महोदय गीतामाश्रित्य बहवः गीतामाश्रित्य बहवः गीतामाश्रित्य बहवः गीतामाश्रित्य बहवः भूभुजो जनकादयः भूभुजो जनकादयः भूभुजो जनकादयः निर्धूतकल्मषालोके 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 गीतायातः परं पदम् गीतायाथ परं पदं गीतायाथ परं पदं गीतामाश्रित्य बहवः भूभुजो जनकादयः गीतामाश्रित्य बहवः भूभुजो जनकादयः गीतामाश्रित्य बहवः भूभुजो जनकादयः निर्धूतकल्मषालोके गीतायातः परं पदम्
निर्धूतकल्मषालोके गीतायाथ परं पदम् निर्धूतकल्मषालोके गीतायाथ परं पदम्। बहुत उत्तम महोदय। श्रीधर महोदय। हाँ महोदय। गीतामाश्रित्य बहवः बुभुजो जनकादयः। गीतामाश्रित्य बहवः भूभुजो जनकादयः। गीतामाश्रित्य बहवः भूभुजो जनकादयः। निर्धूतकल्मषालोके गीतायातः परं पदम्। निर्धूतकल्मषालोके गीतायातः परं पदम्। निर्धूतकल्मषालोके गीतायातः परं पदम्। गीतामाश्रित्य बहवः भूभुजो जनकादयः। निर्धूतकल्मषालोके गीतायातः परं पदम्। गीतामाश्रित्य बहवः भूभुजो जनकादयः। निर्धूतकल्मषालोके गीतायातः परं पदम्। गीतामाश्रित्य बहवः भूभुजो जनकादयः। निर्धूतकल्मषालोके गीतायातः परं पदम्। बहुत उत्तम महोदय। श्वेता भगिनी। Yes, महोदय। गीतामाश्रित्य बहवः भूभुजो जनकादयः। निर्धूतकल्मषालोके गीतायातः परं पदम्। गीतामाश्रित्य बहवः भूभुजो जनकादयः। निर्धूतकल्मषालोके गीतायातः परं पदम्। बहुत उत्तम भगिनी। Let us go to the next. वैद्यनाथन महोदय। Yes, sir. गीतायाः पठनं कृत्वा गीताया पठनं कृत्वा गीताया पठनं कृत्वा माहात्म्यं नैव यः पठेत् माहात्म्यं नैव यः पठेत् माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य वृथा पाठो भवेत् यस्य वृथा पाठो भवेत् यस्य श्रम एव ह्युदाहृतः श्रम एव श्रुता हृदः श्रम एव श्रुता हृदः गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् गीताया पठनं कृत्वा माहात्म्यं नैव यः पठेत् गीताया पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य श्रम एव ह्युदाहृतः वृथा पाठो भवेत् यस्य श्रम एव श्रुता हृदः वृथा पाठो भवेत् यस्य श्रम एव श्रुता हृदः। उत्तमं महोदय। दुर्गाराव भगिनी। यस् महोदय। गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् गीताया पठनं कृत्वा माहात्म्यं नैव यः पठेत् गीताया पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य
श्रम एव ह्युदाहृतः वृथा पाठो भवेत् तस्य श्रम एव ह्युदाहृतः वृथा पाठो भवेत् तस्य श्रम एव ह्युदाहृतः बहु उत्तम भगिनी, लेट अस कंप्लीटली। गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य श्रम एव ह्युदाहृतः गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य श्रम एव ह्युदाहृतः गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य श्रम एव ह्युदाहृतः बहु उत्तमं भगिनी। श्वेता भगिनी। Yes, Mहोदय। गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य श्रम एव ह्युदाहृतः गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य श्रम एव ह्युदाहृतः। बहुत उत्तमं भगिनी। गायत्री भगिनी। यस महोदय। एतन्माहात्म्य संयुक्तं गीताभ्यासं करोति यः एतन्माहात्म्य संयुक्तं एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः गीताभ्यासं करोति यः गीताभ्यासं करोति यः सतत्फलमवाप्नोति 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 दुर्लभां गतिमाप्नुयात् दुर्लभां गतिमाप्नुयात् दुर्लभां गतिमाप्नुयात् दुर्लभां गतिमाप्नुयात्। उत्तमं भगिनी, लेट अस जॉइन नाउ। एतन्माहात्म्य संयुक्तं गीताभ्यासं करोति यः एतन्माहात्म्यै संयुक्तं गीताभ्यासं करोति यः एतन्माहात्म्यं संयुक्तं गीताभ्यासं करोति यः सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात्। बहुत उत्तमं भगिनी। प्रणव महोदय। यस महोदय। एतन्माहात्म्य संयुक्तं गीताभ्यासं करोति यः एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् एतन्माहात्म्य संयुक्तं गीताभ्यासं करोति यः
सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात्। एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात्। एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात्। बहुत उत्तम महोदय। श्वेता भगिनी। यस् महोदय। एतन्माहात्म्यसंयुक्तः युक्तम्। ओके। एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात्। एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात्। बहुत उत्तम भगिनी। शंकरराव महोदय। Yes, Mother. सूत उवाच Suta uvacha. Suta uvacha. माहात्म्यमेतद्गीतायाः माहात्म्यमेतद्गीतायाः Mahatmata Gitaya. Mahatmya Mahatmya Gitaya. मया Mahatmya प्रोक्तं सनातनम् Maya Proktam Sanatanam. Maya Proktam Sanatanam. गीतान्ते च पठेद्यस्तु Gitante cha patadestu. पठेद्यस्तु Gitante cha patedyastu. Gitante cha patedyastu. यदुक्तं तत्फलं लभेत् Yaduktam tat phalam labet. Yaduktam tat phalam labet. सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनम् Suta uhacha. Mahatmaye tad gitaya. Maya proktam sanatanam. Suta uvacha. Mahatmaye माहात्म्यमेतद्गीतायाः Mahatmaye tad gitaya. Maya proktam sanatanam. गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत् Gitante cha patedyastu. Yaduktam tat phalam labet. Gitante cha patedyastu. Yaduktam tat phalam labet. उत्तमं महोदय। श्रीधर महोदय। हाँ महोदय। सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनम् सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनम्। सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनम्। गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत् गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्। गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्।
सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्। सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्। सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्। उत्तमं महोदय। श्वेता भगिनी। Yes, Mother. सूत उवाच माहात्म्यमेतत् गीताया मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्। सूत उवाच माहात्म्यमेतत् गीताया मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्। बहु उत्तमं भगिनी। गो टु द नेक्स्ट वन। शिवा मुत्तुस्वामी महोदय। शिवा मुत्तुस्वामी महोदय। Namaste, sir. नमस्ते। श्रौणक उवाच। Sir, I don't have English version that has 24. But this, I will send it to you. Oh, okay, but I cannot read it from the screen. No, Shraunaka Uvacha. Mahodaya, please send PDF later. PDF. Oh, okay, I will send it. Okay. Shraunaka Uvacha. Shraunata Uvacha. 2 times. Oh, Shraunata Uvacha. Gita Yashtaiva Mahatmyam. Gita Yastavya Mahatmyam. Gita Yashtaiva Mahatmyam. Gita Yashtaya Mahatmyam. Yathavastutame pada. Yathavastutame pada. Yathavastutame tada. Pada. Yathavastutame pada. Purana Rajana Kshetre. Purana Rajasa Kshetre. Rajana Kshetre. Purana Rajasa Kshetre. Yatena Muninoditam. Yatena Muni Noditam. Noditam. Yatena Muninoditam. Yatena Muni Notinam. Yeah, today after the class I will send it. You will revise it tomorrow. Shubha Narayan Bhagini. Thank you. Prabhu, even I don't have the script, Prabhu. I can't read Sanskrit and. But Sanskrit you cannot read? No, I can't read both the script, Prabhu. Okay. Who can read? Vaidyanathan Mahodaya? Sir, no, sir. My Sanskrit is very limited. You cannot read? No, sir. Durga I also Bhagini? don't have the 24th. Durga Bhagini? Yes, Mahodaya. You can read? Maybe try. I will try. Okay. Gayatri Bhagini? Yes, Mahodaya. You can read? Yes, Mahodaya. Shraunaka Uvacha. Shaunaka Uvacha. Shaunaka Uvacha. Gita Yashtaiva Mahatmyam. Gita Yashtaiva Mahatmyam. Very good. Gita Yashtaiva Mahatmyam.
यथा वस्तुत मे पदा यथा वस्तुत मे पदा यथा वस्तुत मे पदा पुराणाराजन क्षेत्रे पुराणाराजन क्षेत्रे पुराणाराजन क्षेत्रे याते न मुनिनोदितम् या तेन मुनिनोदितम् या तेन मुनिनोदितम् बहु उत्तमं भगिनी प्रणव महोदय Yes, Mahodaya. you can read Sanskrit Kannada Yes, yes. श्रौणक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुत मे पदा श्रौनक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुत मे पदा श्रौनक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुत मे पदा पुराणाराजन क्षेत्रे यातेन मुनिनोदितम् पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् श्रौणक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुत मे पदा पुराणाराजन क्षेत्रे यातेन मुनिनोदितम् श्रौनक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुत मे पदा पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् श्रौनक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुत मे पदा पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् बहु उत्तमं श्वेता भगिनी कैन यू chant? Yes, Mahodaya. श्रौनक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुत मे पद पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् श्रौनक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुत मे पद पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् बहु उत्तमं भगिनी बहु టైం ఉండాలి కదా నా స్నానం అవ్వాలి నేను బట్టలన్నీ కొనుక్కోవాలి ఇవంతా ఉన్నాయి కదా what madam okay Shivamurthy Swami only Vaidyanathan కెన్ ఐ ట్రై oh yeah try madam శ్రౌణక ఉవాచ गीतायाश्चैव माहात्म्यं गीताया शौचमाहात्म्यं गीतायाश्चैव माहात्म्यं गीतायाश्चैव माहात्म्यं यथा वस्तुत मे पदा यदा वस्तुत मे पदा यदा यथा वस्तुत मे पदा यथा वस्तुत मे पदा पुराणाराजन क्षेत्रे यातेन मुनिनोदितम् yeah Vaidyanathan Mahodaya Yes, sir. your number is 93635
46726, you know? Yes, sir. Yes, sir. Okay. I will send it to you very well. Thank you, sir. Let us revise. This all I have to translate in Telugu, then we can do it. Yeah, try. English I will send. Okay, ma'am. Shubha Narayan Bagini? No, we started from you. Yes, Prabhu. Okay. Yeah, you can chant this. 15th Prabhu. Revision, yeah. Okay. गीताया श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौ तीर्णेकं तदर्धौ वा श्लोकानां यः पठेन्नरः. Uttamam Bagini. Shweta Bagini? Yes, Mother. Gitaya. Can you chant or shall I? I can try. You chant, Mother. try. Okay, ma'am. गीताया श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौ त्रीणेकं तदर्धौ वा श्लोकानायः पठे नरः. Bahuttamam Bagini. Gayatri Bagini? Yes, Mahodaya. Can you chant? I'll try. Chandralokamavapnoti varshanam yuttadru Varshanamayutan dhruvam. varshanam ayutam dhruvam Gita patasya mahapyuktaha mruto manushatam prajet Mruto manushataurajet. mruto manushatam prajet. Uttamam Bagini. Shweta Bagini, you chant this also. चन्द्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवं गीतापाठसमायुक्तः मृतोमानुषताव्रजेत्. Uttamam Bagini. Uttamam Bagini. Shravan, Pranav Mahodaya. Yes, Mahodaya. Can you chant? गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् गीतेत्युच्चारसंयुक्तः म्रियमाणो गतिर्लभेत्. Bahuttamam. Bahuttamam. Vaidyanathan Mahodaya. Yes, sir. Can you chant this? I'll try. Gita Tashravana Sakto Saktaha. Saktaha Mahapapayutopi va Vaikuntam Samavapnoti Vishnuna Saha Modate. Bahuttamam Mahodaya. Okay, thanks. Okay. Durga Rao Bagini, can you chant this? Yes, Mahodaya. गीतार्थश्रवणासक्ता महापापयुतो No, this is Geetartham Dhyayate Nitya. Okay. Next. Is it next? I made a mistake. No. गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेय देहान्ते परमं पदम्. Bahuttamam Bagini. Shankar Rao Mahodaya. Gita Mashritya Bahavaha. Bahavaha. Gita Mashritya Bahavaha Bhubhujo Janakadayaha Nirtula Kalmasha Loke Gitaya
परम पदम परमं उत्तमं पदम् महोदय पदम शुभा नारायण भगिनी कैन यू ट्राई दिस Yes, Prabhu. गीतायाः पठनं कृत्वा महात्म्यं यः पठेत् वृथा पाठो भवेत् तस्य श्रम एव युताः कृतः. उत्तमं भगिनी यू कैन आल्सो ट्राई दिस Yeah. एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः स तत्फलमवाप्नोति दुर्लभं गतिमाप्नुयात्. उत्तमं भगिनी श्रीधर महोदय हा महोदय Can you सूत try this? उवाच माहात्म्यमेतत् गीतायाः मया प्रोक्तं सनातनं गीतां ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत् बहु उत्तमं महोदय कैन यू ट्राई दिस आल्सो श्रौनक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुतमे पद पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् बहु उत्तमं महोदय बहु उत्तमं लेट अस क्लोज ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति शांति शांतिः समापयामः thank you all for joining please don't miss class tomorrow we may finish this complete this and go to Gita Arati. Thank you all of you. धन्यवाद महोदय धन्यवाद धन्यवाद महोदय. Thank you, sir. Thank you, Prabhu. धन्यवाद Thank you.